ओम मा हरिः ओम मा देवीस्तिस्रस्तिस्रो देवीः पतिमेन्द्रमवर्धयन्ना अस्पृच्छद्भारती दिवगुं रुद्रैर्जज्ञगुं सरस्वतीडा वसुमती गृहान् वसुवने वसुधे यस्य व्यन्तु जज देवीस्तिस्रस्तिस्रो देवीः पतिमेन्द्रमवर्धयन्ना अस्पृच्छद्भारती दिवगुं रुद्रैर्जज्ञगुं सरस्वतीडा वसुमती गृहान् वसुवने वसुधे यस्य व्यन्तु जज आयुख्यं वर्चस्य गुं रायसपोखमौद्भिदं इदगुं हिरण्यं वर्चस्व जैत्राया विशता धूमम् आयुख्यं वर्चस्य गुं रायसपोखमौद्भिदम् इदगुं हिरण्यं वर्चस्व जैत्राया विशता धूमम् हरिः ओम।